श्रीब्रह्मास्त्रबगलामुखी कवचं। श्रीगणेशाय नमः। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंहिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप्छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां। पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां। पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां। त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां। वज्रारिरसनापासमुद्गरं दधतीं करैः। महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां। प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां। सुभक्तदुःखहरणे दयाद्रां नीलवत्सलां। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचं। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बाचरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप्छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रारिरसनापासमुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयाद्रां नीलवत्सलां एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा मोहिनी नासिकां पातु श्रीदेवी बगलामुखी ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके अकल्मषा मुखे पातु चिबुके बगलामुखी धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी भुजौ मे पातु सततं बगला सुस्मिता परा बगला मे सदा पातु कर्पूरे कमलोद्भवा बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका बगला जानुनी पातु जानयुग्मं च नित्यसः जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः रणे राजकुले वादे महायोगे महाभये बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात् न तस्य शत्रवः केऽपि सखायः सर्व एव च बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात् शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत् तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात् द्वितीया सूर्यवारेण यदा भवति पद्मभूः तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात् याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत् ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्यात् श्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमाप्नुयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंहिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमाप्नुयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप्छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रारिरसनापासमुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यसः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं। त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं। न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं। नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च अस्यानुष्टुप् छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रारिरसनापासमुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः। इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं सतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमाप्नुयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंहिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमाप्नुयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप् छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां। पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां। पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां। त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां। वज्रारिरसनापासमुद्गरं दधतीं करैः। महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां। प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां। सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचं। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं। त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदं बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं। न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं। नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमम्। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयम्। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप् छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रारिरसनापासमुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः। इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवाप्नुयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमाप्नुयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीम्। जयदं बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमाप्नुयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षाद्वैलोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंहिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमाप्नुयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयम्। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप् छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां। पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां। पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां। त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां। वज्रारिरसनापासमुद्गरं दधतीं करैः। महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां। प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां। सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचं। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं। त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं। न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं। नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। 28 हेतुमाद्यं ब्रह्मास्त्रमुत्तमम्। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयम्। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप् छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रारिरसनापासमुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः। इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकम्। त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादिपीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीम्। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षाद्वैलोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप्छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां। पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां। पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां। त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां। वज्रारिरसनापासमुद्गरं दधतीं करैः। महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां। प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां। सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः। इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं। त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदं बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं। न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं। नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप्छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां। पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां। पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलां। त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां। वज्रारिरसनापासमुद्गरं दधतीं करैः। महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां। प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां। सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानी बगलाकवचं स्मरेत्। अथ रक्षाकवचं। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता। बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी। त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा। मोहिनी नासिकां पातु श्रीदेवी बगलामुखी। ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला। सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके। अकल्मषा मुखे पातु चिबुके बगलामुखी। धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी। शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका। कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी। भुजौ मे पातु सततं बगला सुस्मिता परा। बगला मे सदा पातु कर्पूरे कमलोद्भवा। बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला। बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं। नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी। स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा। उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता। पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता। पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी। करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी। भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा। लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका। बगला जानुनी पातु जानयुग्मं च नित्यशः। जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता। चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः। पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी। सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी। ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः। कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः। ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः। रणे राजकुले वादे महायोगे महाभये। बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात्। न तस्य शत्रवः केऽपि सखायः सर्व एव च। बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात्। शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः। रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः। सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत्। तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः। नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात्। द्वितीया सूर्यवारेण यदा भवति पद्मभूः। तस्यां जातं शतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात्। यातातुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः। सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः। दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे। सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत्। ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे। भूतप्रेतपिशाचादि पीडा तस्य न जायते। द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः। स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं। जयदम्बोधनं कामममुकं देहि मे शिवे। जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं। न स सिद्धिमवाप्नोति साक्षाद्वै लोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं। नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीबगलायै नमः। श्रीब्रह्मोवाच। विश्वेश दक्षिणामूर्ते निगमागमवित्प्रभो। मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंज्ञिता। तस्य मे कवचं ब्रूहि येनाहं सिद्धिमापुनीयात्। भवामि वज्रकवचं ब्रह्मास्त्रन्यासमात्रतः। श्रीदक्षिणामूर्तिरुवाच। शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं। यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः। सुदर्शनं मया दत्तं कृपया विष्णवे तथा। तद्वद्ब्रह्मास्त्रविद्यायाः कवचं कवयाम्यहम्। अष्टाविंशत्यस्त्रहेतुमाद्यं ब्रह्मास्त्रमुत्तमं। सर्वतेजोमयं सर्वं सामर्थ्यं विग्रहं परं। सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं। सर्वपच्छैलराशीनामस्त्रकं कुलिशोपमं। न तस्य शत्रवश्चापि भयं चौर्यभयं जरा। नरा नार्यश्च राजेन्द्र खगा व्याघ्रादयोऽपि च। तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः। यस्य देहे न्यसेद्धीमान् कवचं बगलामयं। स एव पुरुषो लोके केवलः शङ्करोपमः। न देयं परशिष्याय शठाय पिशुनाय च। दातव्यं भक्तियुक्ताय गुरुदासाय धीमते। कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च। अस्यानुष्टुप्छन्दः स्यात् श्रीबगला चास्य देवता। बीजं श्रीवह्निजाया च शक्तिः श्रीबगलामुखी। कीलकं विनियोगश्च स्वकार्ये सर्वसाधके। अथ ध्यानम्। शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां। पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां। पीनोन्नत्कुचां स्निग्धां पीतलाङ्गीं सुपेशलाम्। त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रारिरसनापासमुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेवनमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयाद्रां नीलवत्सलाम्। एवं ध्यात्वा परेशानि बगलाकवचं स्मरेत्। अथ रक्षाकवचम्। बगला मे शिरः पातु ललाटं ब्रह्मसंस्तुता बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी त्रिनेत्रा चाक्षुषी पातु स्तम्भनी गण्डयोस्तथा मोहिनी नासिकां पातु श्रीदेवी बगलामुखी ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके अकल्मषा मुखे पातु चिबुके बगलामुखी धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी शुद्धस्वर्णनिभा पातु कण्ठमध्ये तथाम्बिका कण्ठमूले महाभोगा स्कन्धौ शत्रुविनाशिनी भुजौ मे पातु सततं बगला सुस्मिता परा बगला मे सदा पातु कर्पूरे कमलोद्भवा बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला बगला श्रीर्हस्तयोश्च कुरुकुल्ला कराङ्गुलिं नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी स्तनौ मे मन्दगमना कुच्छयोर्योगिनी तथा उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता पुष्टिं मुद्गरहस्ता च पातु नो देववन्दिता पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी करौ रामप्रिया पातु ऊरु युग्मं महेश्वरी भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका बगला जानुनी पातु जानयुग्मं च नित्यसः जङ्घे पातु जगद्धात्री गुल्फौ रावणपूजिता चरणौ दुर्जया पातु पीताम्बाचरणाङ्गुलीः पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा ह्यधः रणे राजकुले वादे महायोगे महाभये बगला भैरवी पातु नित्यं क्लीङ्काररूपिणी। फलश्रुतिः इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकं त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवापुनीयात् न तस्य शत्रवः केऽपि सखायः सर्व एव च बलेनाकृष्य शत्रुं स्यात् सोऽपि मित्रत्वमापुनीयात् शत्रुत्वे मरुता तुल्यो धनेन धनदोपमः रूपेण कामतुल्यः स्याद् आयुषा शूलधृक्षमः सनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत् तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः नारी वापि प्रयत्नेन वाञ्छितार्थमवापुनीयात् द्वितीया सूर्यवारेण यदा भवति पद्मभूः तस्यां जातं सतावृत्त्या शीघ्रं प्रत्यक्षमापुनीयात् याता तुरीयं सन्ध्यायां भूशय्यायां प्रयत्नतः सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः दारिद्र्यान्मुच्यते चासु स्थिरा लक्ष्मीर्भवेद्गृहे सर्वान् कामानवाप्नोति सविशो निर्विशो भवेत् ऋणं निर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे भूतप्रेतपिशाचादि पीडा तस्य न जायते द्युमणिर्भ्राजते यद्वत् तद्वत् स्याच्छ्रीप्रभावतः स्थिरा भया भवेत् तस्य यः स्मरेद्बगलामुखीं जयदं बोधनं कामममुकं देहि मे शिवे जपस्यान्ते स्मरेद्यो वै सोऽभीष्टफलमापुनीयात्। इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षाद्वैलोकपूजितः। तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान्महेशानसमो भवेत्। श्रीदक्षिणामूर्तिसंहितायां ब्रह्मास्त्रबगलामुखी कवचं सम्पूर्णम्।